ॐ श्री गणेशाय नमः। अथ श्री रुद्राभिषेकस्तोत्रम्। नमो भवाय शर्वाय रुद्राय वरदाय च पशूनां पतये नित्य उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मखघ्नाय नमोस्त्वन्दकघातिने कुमारगुरवे तुभ्यं नीलग्रीवाय वेधसे पिनाकिने हविष्याय सत्याय विभवे सदा विलोहिताय धूम्राय व्याधायानपराजिते नित्यं नीलशिखण्डाय शूलिने दिव्यचक्षुषे होत्रे पोत्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिका भर्त्रे सर्वदेवस्तुताय च वृषध्वजाय मुण्डाय जटिने ब्रह्मचारिणे तप्यमानाय सलिले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते नमो नमस्ते सेव्याय भूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शंकराय शिवाय च नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। अभिगम्याय काम्याय स्तुत्यायार्याय सर्वदा नमोऽस्तु देवदेवाय महाभूतधराय च नमो विश्वस्य पतये पत्तीनां पतये नमः। नमो विश्वस्य पतये महतां पतये नमः। नमः सहस्रशिरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो संख्योय कर्मणे नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिद्ध्यतां नो वरः प्रभो। संजय उवाच एवं स्तुत्वा महादेवं वासुदेवः सहार्जुनः प्रसादयामास भवं तदा ह्यस्त्रोपलब्धये। श्रीमहारुद्रस्तोत्रम्। वाण्या ओंकाररूपिण्या अन्त उक्तोऽस्य नान्यथा सुरस्त्रिभुवनेशः सनः सर्वान्तः स्थितोऽवतो देवोऽयं सर्वदेवाद्यः सूरिरुन्मत्तवत्स्थितः वाहो बलिवर्धकोऽस्य याञ्जकस्येष्टदः सतो नन्दिस्कन्धाधिरूढोऽपि त्रिप्रमित्यतिगः श्वभूः दशायस्य न शम्भुं तं सन्तं वन्देऽखिलात्मकं सद्यो जातोऽष्टमूर्तिः स भूतवन्दिस्तुतो जितः रक्ष्यमनमथ हन्नाथ तोकधर्माणमध्यमां स्वतो हेतोर्जगद्धेतो दयानाथाम्बिकापते तीव्रा सुहृत्त्रिविदहर्त्रा पान्मृत्योश्च मामव कृतागसमपि त्राह्यत्रे मृत्योस्त्वं च भिषक्तमः तत्सन्धिं भिन्धि सर्वाक योनिर्मुञ्चस्व मां शिव। श्रीदपुष्टिदत्ते व्याप्तं दिक्षु क्षीरनिभं यशः रुङ्माष्टिकृदृष्टमां त्वं गङ्गायनमूर्ध्निसर्जटात् दृष्टा वसति सर्वत्र बत मामीक्षसे न किं स्तुतेर्धर्मेश शक्तिर्निरस्तमृत्यो न मे जते तिष्ठानन्दचित्ते मे समन्तात् परिपालय। श्रीशिवकृपा प्रार्थना। नमो नमस्ते गिरिजासहाय नमो नमस्ते पुनरिन्दुमौले नमो नमस्तेस्तु पुनर्नमस्ते नमो नमस्ते करुणासमुद्र। श्रीमन्महारुद्र नमो नमस्ते श्रीवीररुद्राय नमो नमस्ते नमो नमस्ते गिरिशत्रिनेत्र नमो नमस्तेस्तु विभूतिगात्र। श्रीनीलकण्ठाय नमो नमस्ते भालप्रदेशानलोचनाय नमो नमस्तेस्तु कपर्दिने नमो नमो नमस्तेऽस्तु सदाशिव प्रभो। मार्ताण्डमण्डलनिवास नमो नमस्ते। मार्ताण्डकुण्डलविराजितभूषणाय मार्ताण्डचण्डकरशङ्कुणमण्टपाय तस्मै मृडाय भगवन् भवते नमोऽस्तु। यद्वीक्षणप्रसरमात्रविधूतपापाः सम्प्राप्नुवन्ति परमं पदमिन्दुमौलेः। तैरेव मां मुहुरपि प्रणमां प्रपश्य पश्याद्यवहनि निकराश्रिततप्तदेहां। माता त्वमेव भगवन् जनकस्त्वमेव मित्रं त्वमेव मम चन्द्रकलावतंस। भ्राता त्वमेव भगवन् गिरिजासहाय त्राता त्वमेव भगवन् हरनीलकण्ठ। त्वं कालकोटविषधारणधीरचित्तः त्वं मारसंहरणकारणभूत एव। ब्रह्माण्डमण्डलसुखण्डनहेतुभूतः त्वामेव तावदधुना शरणं प्रपन्नाः। तन्नाम कीर्तनसुधा सपानपीनो दीनोऽपि दैन्यमपहाय दिवं प्रयाति। पश्चाद्दुपैति परमं पदमीशतेन तद्भाग्ययोग्यकरुणां कुरु मामपीश। नमो भवाय शर्वाय रुद्राय वरदाय च पशूनां पतये नित्य मुग्राय च कपर्दिने। महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मखघ्नाय नमोऽस्त्वन्धकघातिने। कुमारगुरवे तुभ्यं नीलग्रीवाय वेधसे पिनाकिने हविष्याय सत्याय विभवे सदा। विलोहिताय धूम्राय व्याधायानपराजिते नित्यं नीलशिखण्डाय शूलिने दिव्यचक्षुषे। होत्रे पोत्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिका भर्त्रे सर्वदेवस्तुताय च। वृषध्वजाय मुण्डाय जटिने ब्रह्मचारिणे तप्यमानाय सलिले ब्रह्मण्यायाजिताय च। विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते नमो नमस्ते सेव्याय भूतानां प्रभवे सदा। ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। अभिगम्याय काम्याय स्तुत्यायार्याय सर्वदा नमोऽस्तु देवदेवाय महाभूतधराय च। नमो विश्वस्य पतये पत्तीनां पतये नमः। नमो विश्वस्य पतये महतां पतये नमः। नमः सहस्रशिरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो संख्योय कर्मणे। नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिद्ध्यतां नो वरः प्रभो। सञ्जय उवाच। एवं स्तुत्वा महादेवं वासुदेवः सहार्जुनः प्रसादयामास भवं तदा ह्यस्त्रोपलब्धये। श्रीमहारुद्रस्तोत्रम्। वाण्या ओंकाररूपिण्या अन्त उक्तोऽस्य नान्यथा सुरस्त्रिभुवनेशः सनः सर्वान्तः स्थितोऽवतो। देवोऽयं सर्वदेवाद्यः सूरिरुन्मत्तवत्स्थितः वाहो बलिवर्धकोऽस्य याञ्जकस्येष्टदः सतो। नन्दिस्कन्धाधिरूढोऽपि त्रिप्रमित्यतिगः श्वभूः दशायस्य न शम्भुं तं सन्तं वन्देऽखिलात्मकं। सद्यो जातोऽष्टमूर्तिः स भूतवन्दिस्तुतो जितः रक्ष्यमनमथ हन्नाथ तोकधर्माणमध्यमां। स्वतो हेतोर्जगद्धेतो दयानाथाम्बिकापते तीव्रा सुहृत्त्रिविदहर्त्रा पान्मृत्योश्च मामव। कृतागसमपि त्राह्यत्रे मृत्योस्त्वं च भिषक्तमः तत्सन्धिं भिन्धि सर्वाक योनिर्मुञ्चस्व मां शिव। श्रीदपुष्टिदत्ते व्याप्तं दिक्षु क्षीरनिभं यशः। रुङ्माष्टिकृदृष्टमां त्वं गङ्गायनमूर्ध्नि सर्जटात् दृष्टा वसति सर्वत्र बत मामीक्षसे न किं। स्तुतेर्धर्मेश शक्तिर्निरस्तमृत्यो न मेजते तिष्ठानन्दद चित्ते मे समन्तात् परिपालय। श्री शिवकृपा प्रार्थना। नमो नमस्ते गिरिजा सहाय, नमो नमस्ते पुनरिन्दुमौले, नमो नमस्ते स्तु पुनर्नमस्ते, नमो नमस्ते करुणासमुद्र। श्रीमन्महारुद्र नमो नमस्ते, श्रीवीररुद्राय नमो नमस्ते, नमो नमस्ते गिरिशत्रिनेत्र, नमो नमस्ते स्तु विभूतिगात्र। श्रीनीलकण्ठाय नमो नमस्ते, भालप्रदेशानलोचनाय नमो नमस्ते स्तु कपर्दिने नमो नमो नमस्ते स्तु सदाशिवप्रभो। मार्ताण्डमण्डलनिवास नमो नमस्ते, मार्ताण्डकुण्डलविराजितभूषणाय मार्ताण्डचण्डकरशङ्कुणमण्टपाय तस्मै मृडाय भगवन् भवते नमोऽस्तु। यद्वीक्षणप्रसरमात्रविधूतपापाः सम्प्राप्नुवन्ति परमं पदमिन्दुमौलेः, तैरेव मां मुहुरपि प्रणमां प्रपश्य पश्याद्यवहनि निकराश्रिततप्तदेहां। माता त्वमेव भगवन् जनकस्त्वमेव मित्रं त्वमेव मम चन्द्रकलावतंस, भ्राता त्वमेव भगवन् गिरिजा सहाय, त्राता त्वमेव भगवन् हरनीलकण्ठ। त्वं कालकोटविषधारणधीरचित्तः त्वं मारसंहरणकारणभूत एव, ब्रह्माण्डमण्डलसुखण्डनहेतुभूतः त्वामेव तावदधुना शरणं प्रपन्नाः। तन्नाम कीर्तनसुधा सपानपीनो दीनोऽपि दैन्यमपहाय दिवं प्रयाति, पश्चाद्दुपैति परमं पदमीशतेन तद्भाग्ययोग्यकरुणां कुरु मामपीश। नमो भवाय शर्वाय रुद्राय वरदाय च पशूनां पतये नित्य मुग्राय च कपर्दिने, महादेवाय भीमाय त्र्यम्बकाय च शान्तये, ईशानाय मखघ्नाय नमोस्त्वन्धकघातिने, कुमारगुरवे तुभ्यं नीलग्रीवाय वेधसे, पिनाकिने हविष्याय सत्याय विभवे सदा, विलोहिताय धूम्राय व्याधायानपराजिते, नित्यं नीलशिखण्डाय शूलिने दिव्यचक्षुषे, होत्रे पोत्रे त्रिनेत्राय व्याधाय वसुरेतसे, अचिन्त्यायाम्बिका भर्त्रे सर्वदेवस्तुताय च, वृषध्वजाय मुण्डाय जटिने ब्रह्मचारिणे, तप्यमानाय सलिले ब्रह्मण्यायाजिताय च, विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते, नमो नमस्ते सेव्याय भूतानां प्रभवे सदा, ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च, नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। अभिगम्याय काम्याय स्तुत्यायार्याय सर्वदा, नमोऽस्तु देवदेवाय महाभूतधराय च, नमो विश्वस्य पतये पत्तीनां पतये नमः। नमो विश्वस्य पतये महतां पतये नमः। नमः सहस्रशिरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो संख्योयकर्मणे, नमो हिरण्यवर्णाय हिरण्यकवचाय च, भक्तानुकम्पिने नित्यं सिद्ध्यतां नो वरः प्रभो। सञ्जय उवाच। एवं स्तुत्वा महादेवं वासुदेवः सहार्जुनः प्रसादयामास भवं। तदा ह्यस्त्रोपलब्धये। श्रीमहारुद्रस्तोत्रम्। वाण्या ओंकाररूपिण्या अन्त उक्तोऽस्य नान्यथा सुरस्त्रिभुवनेशः सनः सर्वान्तः स्थितोऽवतो देवोऽयं सर्वदेवाद्यः सूरिरुन्मत्तवत्स्थितः वाहो बलिवर्धकोऽस्य याञ्जकस्येष्टदः सतो। नन्दिस्कन्धाधिरूढोऽपि त्रिप्रमित्यतिगः श्वभूः दशायस्य न शम्भुं तं सन्तं वन्देऽखिलात्मकं सद्यो जातोऽष्टमूर्तिः स भूतवन्दिस्तुतो जितः रक्ष्यमनमथ हन्नाथ तोकधर्माणमध्यमां स्वतो हेतोर्जगद्धेतो दयानाथाम्बिकापते तीव्रा सुहृत्त्रिविदहर्त्रा पान्मृत्योश्च मामव कृतागसमपि त्राह्यत्रिमृत्योस्त्वं च भिषक्तमः तत्सन्धिं भिन्धि सर्वाक योनिर्मुञ्चस्व मां शिव। श्रीदपुष्टिदत्ते व्याप्तं दिक्षु क्षीरनिभं यशः रुङ्मार्ष्टिकृदृष्टमां त्वं गङ्गायनमूर्ध्नि सर्जटात् दृष्टा वसति सर्वत्र बत मामीक्षसे न किं स्तुतेर्धर्मेश शक्तिर्निरस्तमृत्यो न मेजते तिष्ठानन्ददचित्ते मे समन्तात् परिपालय। श्रीशिवकृपा प्रार्थना। नमो नमस्ते गिरिजासहाय नमो नमस्ते पुनरिन्दुमौले नमो नमस्तेस्तु पुनर्नमस्ते नमो नमस्ते करुणासमुद्र। श्रीमन्महारुद्र नमो नमस्ते श्रीवीररुद्राय नमो नमस्ते नमो नमस्ते गिरिशत्रिनेत्र नमो नमस्तेस्तु विभूतिगात्र। श्रीनीलकण्ठाय नमो नमस्ते भालप्रदेशानलोचनाय नमो नमस्तेस्तु कपर्दिने नमो नमो नमस्तेस्तु सदाशिवप्रभो। मार्ताण्डमण्डलनिवास नमो नमस्ते मार्ताण्डकुण्डलविराजितभूषणाय मार्ताण्डचण्डकरशङ्कुणमण्टपाय तस्मै मृडाय भगवन् भवते नमोऽस्तु। यद्वीक्षणप्रसरमात्रविधूतपापाः सम्प्राप्नुवन्ति परमं पदमिन्दुमौलेः तैरेव मां मुहुरपि प्रणमां प्रपश्य पश्याद्यवहनि निकराश्रिततप्तदेहां। माता त्वमेव भगवन् जनकस्त्वमेव मित्रं त्वमेव मम चन्द्रकलावतंस भ्राता त्वमेव भगवन् गिरिजासहाय त्राता त्वमेव भगवन् हरनीलकण्ठ। त्वं कालकोटविषधारणधीरचित्तः त्वं मारसंहरणकारणभूत एव ब्रह्माण्डमण्डलसुखण्डनहेतुभूतः त्वामेव तावदधुना शरणं प्रपन्नाः। तन्नाम कीर्तनसुधा सपानपीनो दीनोऽपि दैन्यमपहाय दिवं प्रयाति पश्चाद्दुपैति परमं पदमीशतेन तद्भाग्ययोग्यकरुणां कुरु मामपीश। नमो भवाय शर्वाय रुद्राय वरदाय च पशूनां पतये नित्य मुग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मखघ्नाय नमोस्त्वन्दकघातिने कुमारगुरवे तुभ्यं नीलग्रीवाय वेधसे पिनाकिने हविष्याय सत्याय विभवे सदा विलोहिताय धूम्राय व्याधायानपराजिते नित्यं नीलशिखण्डाय शूलिने दिव्यचक्षुषे होत्रे पोत्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिका भर्त्रे सर्वदेवस्तुताय च वृषध्वजाय मुण्डाय जटिने ब्रह्मचारिणे तप्यमानाय सलिले। ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते। नमो नमस्ते सेव्याय भूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शंकराय शिवाय च। नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। अभिगम्याय काम्याय स्तुत्यायार्याय सर्वदा नमोऽस्तु देवदेवाय महाभूतधराय च। नमो विश्वस्य पतये पत्तीनां पतये नमः। नमो विश्वस्य पतये महतां पतये नमः। नमः सहस्रशिरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो संख्योय कर्मणे नमो हिरण्यवर्णाय हिरण्यकवचाय च। भक्तानुकम्पिने नित्यं सिद्ध्यतां नो वरः प्रभो। संजय उवाच। एवं स्तुत्वा महादेवं वासुदेवः सहार्जुनः प्रसादयामास भवं तदा ह्यस्त्रोपलब्धये। श्रीमहारुद्रस्तोत्रम्। वाण्या ओंकाररूपिण्या अन्त उक्तोऽस्य नान्यथा सुरस्त्रिभुवनेशः सनः सर्वान्तः स्थितोऽवतो देवोऽयं सर्वदेवाद्यः सूरिरुन्मत्तवत्स्थितः वाहो बलिवर्धकोऽस्य याञ्जकस्येष्टदः सतो। नन्दिस्कन्धाधिरूढोऽपि त्रिप्रमित्यतिगः श्वभूः दशायस्य न शम्भुं तं सन्तं वन्देऽखिलात्मकं सद्यो जातोऽष्टमूर्तिः स भूतवन्दिस्तुतो जितः रक्ष्यमनमथ हन्नाथ तोकधर्माणमध्यमां स्वतो हेतोर्जगद्धेतो दयानाथाम्बिकापते तीव्रा सुहृत्त्रिविदहर्त्रा पान्मृत्योश्च मामव कृतागसमपि त्राह्यत्रे मृत्योस्त्वं च भिषक्तमः तत्सन्धिं भिन्धि सर्वाक योनिर्मुञ्चस्व मां शिव। श्रीदपुष्टिदत्ते व्याप्तं दिक्षु क्षीरनिभं यशः रुङ्माष्टिकृदृष्टमां त्वं गङ्गायनमूर्ध्नि सर्जटात् दृष्टा वसति सर्वत्र बत मामीक्षसे न किं स्तुतेर्धर्मेश शक्तिर्निरस्तमृत्यो न मे जते तिष्ठानन्दचित्ते मे समन्तात् परिपालय। श्रीशिवकृपा प्रार्थना। नमो नमस्ते गिरिजासहाय नमो नमस्ते पुनरिन्दुमौले नमो नमस्तेस्तु पुनर्नमस्ते नमो नमस्ते करुणासमुद्र। श्रीमन्महारुद्र नमो नमस्ते श्रीवीररुद्राय नमो नमस्ते नमो नमस्ते गिरिशत्रिनेत्र नमो नमस्ते स्तु विभूतिगात्र। श्रीनीलकण्ठाय नमो नमस्ते भालप्रदेशानलोचनाय नमो नमस्ते स्तु कपर्दिने नमो नमो नमस्ते स्तु सदाशिवप्रभो। मार्ताण्डमण्डलनिवास नमो नमस्ते मार्ताण्डकुण्डलविराजितभूषणाय मार्ताण्डचण्डकरशङ्कुणमण्टपाय तस्मै मृडाय भगवन् भवते नमोऽस्तु। यद्वीक्षणप्रसरमात्रविधूतपापाः सम्प्राप्नुवन्ति परमं पदमिन्दुमौलेः तैरेव मां मुहुरपि प्रणमां प्रपश्य पश्याद्यवहनि निकराश्रिततप्तदेहां। माता त्वमेव भगवन् जनकस्त्वमेव मित्रं त्वमेव मम चन्द्रकलावतंस भ्राता त्वमेव भगवन् गिरिजासहाय त्राता त्वमेव भगवन् हरनीलकण्ठ। त्वं कालकोटविषधारणधीरचित्तः त्वं मारसंहरणकारणभूत एव ब्रह्माण्डमण्डलसुखण्डनहेतुभूतः त्वामेव तावदधुना शरणं प्रपन्नाः। तन्नाम कीर्तनसुधा सपानपीनो दीनोऽपि दैन्यमपहाय दिवं प्रयाति। पश्चादुपैति परमं पदमीशतेन तद्भाग्ययोग्यकरुणां कुरु मामपीश। नमो भवाय शर्वाय रुद्राय वरदाय च पशूनां पतये नित्य मुग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मखघ्नाय नमोस्त्वन्धकघातिने कुमारगुरवे तुभ्यं नीलग्रीवाय वेधसे पिनाकिने हविष्याय सत्याय विभवे सदा विलोहिताय धूम्राय व्याधायानपराजिते नित्यं नीलशिखण्डाय शूलिने दिव्यचक्षुषे होत्रे पोत्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिका भर्त्रे सर्वदेवस्तुताय च वृषध्वजाय मुण्डाय जटिने ब्रह्मचारिणे तप्यमानाय सलिले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते नमो नमस्ते सेव्याय भूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शंकराय शिवाय च नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। अभिगम्याय काम्याय स्तुत्यायार्याय सर्वदा नमोऽस्तु देवदेवाय महाभूतधराय च नमो विश्वस्य पतये पत्तीनां पतये नमः। नमो विश्वस्य पतये महतां पतये नमः। नमः सहस्रशिरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो संख्योय कर्मणे नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिद्ध्यतां नो वरः प्रभो। संजय उवाच एवं स्तुत्वा महादेवं वासुदेवः सहार्जुनः प्रसादयामास भवं तदा ह्यस्त्रोपलब्धये। श्रीमहारुद्रस्तोत्रम्। वाण्या ओंकाररूपिण्या अन्त उक्तोऽस्य नान्यथा सुरस्त्रिभुवनेशः सनः सर्वान्तः स्थितोऽवतो देवोऽयं सर्वदेवाद्यः सूरिरुन्मत्तवत्स्थितः वाहो बलिवर्धकोऽस्य याञ्जकस्येष्टदः सतो नन्दिस्कन्धाधिरूढोऽपि त्रिप्रमित्यतिगः श्वभूः दशायस्य न शम्भुं तं सन्तं वन्देऽखिलात्मकं सद्यो जातोऽष्टमूर्तिः स भूतवन्दिस्तुतो जितः रक्ष्यमनमथ हन्नाथ तोकधर्माणमध्यमां स्वतो हेतोर्जगद्धेतो दयानाथाम्बिकापते तीव्रा सुहृत्त्रिविदहर्त्रा पान्मृत्योश्च मामव कृतागसमपि त्राह्यत्रे मृत्योस्त्वं च भिषक्तमः तत्सन्धिं भिन्धि सर्वाक योनिर्मुञ्चस्व मां शिव। श्रीदपुष्टिदत्ते व्याप्तं दिक्षु क्षीरनिभं यशः रुङ्माष्टिकृदृष्टमां त्वं गङ्गायनमूर्ध्निसर्जटात् दृष्टा वसति सर्वत्र बत मामीक्षसे न किं स्तुतेर्धर्मेश शक्तिर्निरस्तमृत्यो न मेजते तिष्ठानन्ददचित्ते मे समन्तात् परिपालय। श्रीशिवकृपा प्रार्थना। नमो नमस्ते गिरिजासहाय नमो नमस्ते पुनरिन्दुमौले नमो नमस्तेस्तु पुनर्नमस्ते नमो नमस्ते करुणासमुद्र। श्रीमन्महारुद्र नमो नमस्ते श्रीवीररुद्राय नमो नमस्ते नमो नमस्ते गिरिशत्रिनेत्र नमो नमस्ते स्तु विभूतिगात्र। श्रीनीलकण्ठाय नमो नमस्ते। भालप्रदेशानललोचनाय नमो नमस्तेस्तु कपर्दिने नमो नमो नमस्तेस्तु सदाशिवप्रभो। मार्ताण्डमण्डलनिवास नमो नमस्ते मार्ताण्डकुण्डलविराजितभूषणाय मार्ताण्डचण्डकरशङ्कुणमण्टपाय तस्मै मृडाय भगवन् भवते नमोऽस्तु। यद्वीक्षणप्रसरमात्रविधूतपापाः सम्प्राप्नुवन्ति परमं पदमिन्दुमौलेः तैरेव मां मुहुरपि प्रणमां प्रपश्य पश्याद्यवहनि निकराश्रिततप्तदेहां। माता त्वमेव भगवन् जनकस्त्वमेव मित्रं त्वमेव मम चन्द्रकलावतंस भ्राता त्वमेव भगवन् गिरिजासहाय त्राता त्वमेव भगवन् हरनीलकण्ठ। त्वं कालकोटविषधारणधीरचित्तः त्वं मारसंहरणकारणभूत एव ब्रह्माण्डमण्डलसुखण्डनहेतुभूतः त्वामेव तावदधुना शरणं प्रपन्नाः। तन्नाम कीर्तनसुधा सपानपीनो दीनोऽपि दैन्यमपहाय दिवं प्रयाति पश्चाद्दुपैति परमं पदमीशतेन तद्भाग्ययोग्यकरुणां कुरु मामपीश।